वासुदेवाय। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच। अधस्ताः सवितुर्योजनायुते स्वर्भानुर्नक्षत्रवच्चरतीत्येके योऽसाविमरुत्वं ग्रहत्वं चालवत् भगवदनुकम्पया स्वयमसुरापि सदः संहिकेयो यतदर्हस्तस्य तात जन्मकर्माणि चोपरिष्टाद् वक्ष्यामः। यदस्तरणेर्मण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते। 12,000 सोमस्य 13,000 राहोर्यः। पर्वणि तद्व्यवधानकृद्वैरानुबन्धः सूर्याचन्द्रमसा बविधावति तन्निशम्योभयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दैत्यमस्त्रं तत्तेजसा दुर्विसहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तमुद्विजमानश्चकितहृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततोऽधस्तात् सिद्धचारणविद्याधराणां सदनानि तावन्मात्र एव। ततोऽधस्ताद् यक्षरक्षः पिशाच प्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुः प्रवाति यावन्मेघा उपलभ्यन्ते। ततोऽधस्ताच्छत योजनान्तर इयं पृथिवी यावद्धंसभासस्येन सुपर्णादयः पतत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमिर्यथा सन्निवेशावस्थानमवनेरप्यधस्तात् सप्तभूविविरा एकैकशो योजनायुतान्तरेणायाम विस्तारेणोपतृप्ता। अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमिति एतेषु हि विलस्वर्गेषु स्वर्गादप्यधिककामभोगैश्वर्यानन्दभूतिविभूतिभिः सुसमृद्ध भवनोद्याना क्रीडविहारेषु दैत्यदानवकाद्रवेया नित्यप्रमदितानुरक्तकलत्रापत्यबन्धुसुहृदनुचरा ग्रहपतय ईश्वरादप्यप्रतिहतकामा मायाविनोदा निवसन्ति येषु महाराजमयेन मायाविना विनिर्मिताः पुरो नानामणिप्रवरप्रवेकविरचित विचित्रभवनप्राकार गोपुरसभा चैत्यचत्तुरायतनादिभिर्नागासुरमिथुनपारावत सुखसारिका कीर्णकृत्रिमभूमिभिर्विविरेश्वरग्रहोत्तमैः समलङ्कृताश्चकासति उद्यानानि चातिथिरामन् इन्द्रियानन्दिभिः कुसुमफलस्तवक सुभगकिसलया वनतरुचिरबिटपबिटपिनां लताङ्गालिङ्गितानां श्रीभिः समिथुन विविध विहङ्गम जलाशयाना ममलजलपूर्णानां जसकुलोल्लङ्घन क्षुभित नीर नीरज कुमुद कुबलय कहलार नीलोत्पल लोहित शतपत्रादिविनेषु कृतनिकेतनानामेकविहारा कुलमधुर विविध स्वानादिविरिन्द्रियोत्सवैरमरलोकश्रियमतिशयितानि यत्र वावनवयमहोरात्रादिभिः कालविभागैरुपलक्ष्यते। यत्र हि महाहि प्रवर शिरोमणयः सर्वं तमः प्रबाधन्ते न वा एतेषु वसतां दिव्यौषधिरसरसायनान्नपानस्नानादिभिरादयो व्याधयो वलीपलितजरादयश्च देहवैवर्णदौर्गन्ध्य स्वेदक्लमग्लानिरिति वयोवस्थाश्च भवन्ति न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजसश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च अथातले मयि पुत्रोऽसुरो बलो निवसति येन वा इह सृष्टाः शर्णवतिर्मायाः काश्चनाद्यापि मायाविनो धारयन्ति यस्य च जृम्भमाणस्य मुखतस्त्रयः स्त्रीगणा उदपद्यन्त स्वैरिण्यः कामिन्यः पुंश्चल्य इति या वै विलायनं प्रविष्टं पुरुषं रसेन हाटिकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मित् सल्लापोऽपि गोहिनादिभिः स्वैरं किल रमयन्ति यस्मिन्नुपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहमित्युतमहागजबलमात्मानमभिमन्यमानः कथते मदान्ध इव। ततोऽधस्तादवितले हरो भगवान् हाटिकेश्वरः स्वपार्षद्भूतगणावृतः प्रजापतिसर्गोपबृंहणाय
भवो भवान्या सह मिथुनीभूत आस्ते यतः प्रवत्ता सरितप्रवरा हाटकी नाम भवयो वीर्येण यत्र चित्रभानुर्मातिरिस्वना समिध्यमान ओजसा पिबति तन्निष्ठयूतं हाटिकाख्यं सुवर्णं भूषणेन सुरेन्द्रा वरोधेषु पुरुषाः सह पुरुषीभिर्धारयन्ति ततोधस्तात् सुतले उदारस्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेनादिते लब्धकायो भूत्वा वटुवामनरूपेण पराचित्तलोकत्रयो भगवदनुकम्पयैव पुनः प्रवेशित इन्द्रादिस्वविद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेणाराधयस्तमेव भगवन्तमाराधनीयमपगतसाध्वस् आस्तेऽधुनापि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तद्भगवत्यशेषजीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवतीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादरसमाहितमनसा सम्प्रतिपादितस्य साक्षात् अपवर्गद्वारस्य यद्विलनिलयैश्वर्यं यस्येह भावच्युत्पतनप्रस्खलनादिषु विवशः सकृन्नामा विगृह्णन् पुरुषः कर्मबन्धनमञ्जसा विधुनोति यस्य हैव प्रतिबाधनं मुमुक्षवोऽन्यथैवोपलभन्ते तद्भक्तानामात्मवतां सर्वेषामात्मन्यात्मदात्मतयैव न वै भगवान् नून मम स्यानुजग्राह यदुत पुनरात्मानुस्मृतिमोसडं मायामयभोगैश्वर्यमेवातनुतेति यत्तद्भगवतानधिगतान्योपायेन याञ्चाच्छलेनापहृत स्वशरीरावशेषितलोकत्रयो वरुणपाशैश्च सम्प्रतिमुक्तो गिरिधर्यां चापविद्ध इति होवाच नूनं बतायं भगवानर्थेषु न निष्णातो योऽसाविन्द्रो यस्य सचिवो मन्त्राय वृत एकान्ततो बृहस्पतिस्तमतिहाय स्वयमुपेन्द्रेणात्मानमया च तात्मनश्चाशिषो नो एव तद्दास्यमति गम्भीरवयसः कालस्य मनवन्तरपरिवृत्तं कियल्लोकत्रयमिदं यस्यानुदास्यमेवास्मत्पितामहः किल बभ्रे न तु स्वपित्यं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथममृजित्कषायः को वास्मद्विधः परिहीण भगवदनुग्रह उपजिगमिषतीति तस्यानुचरितमपरिष्टाद् विस्तरिष्यते यस्य भगवान् स्वयमखिलजगद्गुरुर्नारायणोद्वारि गदापाणिर्वतिष्ठते निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदादशकन्धरो योजनायुतायुतं दिग्विजय उच्चाटितः ततोधस्तात्तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकी संचिकीर्षुणा निर्दग्ध स्वपुरत्रयस्तत्प्रसादाल्लब्धपदो माया विनामाचार्यो महादेवेन परिरक्षितो विगत सुदर्शन भयो महीयते ततोधस्तान् महातले काद्रवेयाणां सर्पाणां नैकशीर्षां क्रोधवशो नाम गणः कुहक तक्षक कालीयसुषेणादिप्रधाना महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहादनवरतमुद्विजमानाः स्वकलत्रापत्यसुहत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततोधस्ताद्रसातले दैतेया दानवाः पणयो नाम निवाति कवचाः कालीया हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरिरेव तेजसा प्रतिहतवलावलेपा विलेसया इव वसन्ति ये वै शर्मयेन्द्रदूत्या बाग्भिर्मन्त्रवर्णाभिरिन्द्राद् बिभ्यति ततोधस्तात् पाताले नागलोकपतयो वासुकी प्रमुखाः शङ्ख कुलिक महाशङ्ख श्वेत धनञ्जय धृतराष्ट्र शङ्ख चूर्ण कम्बलास्वतरदेव दत्तादयो महाभोगिनो महामर्षा निवसन्ति येषाम् हवै पञ्चसप्तदशशतसहस्रशीर्षाणां फणासु विरचिता महामणयो रोचष्णवः पातालविवरतिमिरनिकरं स्वरोचिषा विधमन्ति
जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे राह्वादिस्थितिविलस्वर्गमर्यादानिरूपणं नाम चतुर्विंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।